स्वर्गापवर्गदे देवी नारायणि नमोस्तु ते कलाकाष्ठादिरूपेण परिणाम प्रदायिनी विश्वस्योपरदौ शक्ते नारायणि नमोस्तु ते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थ साधिके े त्र्यम्बगे गौरी नारायणि नोस्तुते ना तृष्टि स्थिति विनाशाना शक्तिभूते सनातनि गुणाश्रये गुणमये नारायणि नोस्तुते ना शरणागद दीनार्थ परित्राण परायणे सर्वस्यार्ति हरे देवि नारायणि न ना वोस्तु ते हंसयुक्त विमानस्ते ब्रह्माणि रूपधारिणि कौशाम्बक्षरिके देवि नारायणि न ना मो त्रिशूलचन्द्राहिधरे महावृषभवाहिनि माहेश्वरी स्वरूपेण नारायणि न ना ते मयूर कुक्कुटवृते नगे कौमारीरूप संस्थाने नारायणि नवोस्तुते शङ्खचक्र गृहीत परमायुधे प्रसीद वैष्णवीरूपे नारायणि नवोस्तु